अर्थतन्त्रोक्तं देवी सूक्तं। नमो देव्ये महादेव्ये शिवाये सततं नमः। नमो भगवते भद्राये नियता प्रणता स्मताम्। रौद्राय नमो नित्याय गौर्ये धात्रे नमो नमः। ज्योत्स्नाय चन्द्ररूपिण्ये शुभाय सततं नमः। कल्याणे प्रणतावृत्तिये सिद्धिगुरुवे नमो नमः। नैरत्ये भृतां लक्ष्म्ये सर्वाण्ये ते नमो नमः। दुर्गाय दुर्गपाराय साराय सर्वकारिण्ये ख्यात्ये तदैव कृष्णाय नुमाय सततं नमः। अतिशोभ्यतिरोद्राय ततस्तस्यै नमो नमः। नमो जगत्प्रतिष्ठाय दिव्यकृत्ये नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दितां नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चैतन्यत्याभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थितां नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थितां नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु सुधारूपेण संस्थितां नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थितां नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थितां नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तिस्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थितां नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थितां नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थितां नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इंद्रायाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः।
चितिरूपेण या कृतस्नर्मे तदव्याप्य स्थितां जगतः नमस्तस्यै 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 नमो नमः स्तुतासुरे पूर्वविष्टुश्रस्या तत्ता सुभद्रेण दिनेषु सेविता करोतु सान शुभहेतेश्वरे शुभानि भद्राणि भियन्तु चापदं या साम्प्रतत्वदैत्यापिते रश्माभिरीशा च सूर्येर्नमस्यते या च समृता तक्षणं ये हन्ति न सर्वापदो भक्तिविनम्रमूर्तिभिः